आता शिर्डी माझे पंढरपूर ही आरती होईल. आरतीनंतर दर्शनास प्रारंभ होईल. अब शिरडी माझे पंढरपुर यह आरती होगी. आरती के बाद दर्शन कतार शुरू होगी. श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय. हरिः ॐ। शन्नो देवीरविष्टय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दास्योऽस्मः। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरुत्यमुख्यं श्रीरामदूतं शरणं प्रपद्ये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजा परिपूर्णार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः वनस्पतरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्रयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमग्रहापयामि दीपं दर्शयामि। साज्जन्यवरद संयुक्तं मन्निनायोजितं मया दीपं गृहान् देवेशो त्रैलोक्यतिमिरापः दीपं दर्शयामि। अत उपहार नैवेद्यं निवेदयामि।